अत्र सुरवाणी ज्ञानमन्दिरम् इति पाठशालायाः पक्षतः आयोजितायाम् अस्याम् ई व्याख्यानमालायां समुपस्थितानां सर्वेषामपि हार्दं स्वागतम्। अद्य अस्याः व्याख्यानमालायाः प्रथमं चक्रम् अस्ति। वयं सर्वे जानीमः, ठाणे नगरे पराष्टेकर महोदयेन यः अत्यन्तं संस्कृतानुरागी आसीत्, तेन 859 तमे वर्षे इयं पाठशाला आरब्धा। बहवः उपक्रमाः पाठशाला द्वारा चाल्यन्ते, संस्कृतपूरकाः उपक्रमाः। तेषाम् अङ्गत्वेन इयं व्याख्यानमाला सद्यः आयोजिता वर्तते। अद्य अस्यां व्याख्यानमालायां प्रथमं पुष्पं गुम्फितुं यः महोदयः उपस्थितः अस्ति, तस्य नाम वर्तते श्रीमान् शिरीषराव फेडसगांवकर महोदयः। महोदयः राष्ट्रीय स्वयंसेवक संघस्य पूर्णकालिक प्रचारकः वर्तते। गत 45 वर्षेभ्यः महोदयः एतद् कार्यं निर्वहति। आदौ संघे बहूनि दायित्वानि निरूढवान्। गत सामान्यतः 14 वर्षेभ्यः संस्कृत भारत्यां विभिन्न दायित्वानि निर्वहन् सद्यः अखिल भारतीय प्रचार प्रमुखः इति दायित्वं महोदयः निर्वहति। संस्कृत कार्य निमित्तम् आदेशं प्रवासं करोति महोदयः। तस्य केन्द्रं वर्तते पुणे। महोदयः अतीव नाम गत 14 वर्षेषु संस्कृत भारतीं प्रविश्य एव संस्कृत पठनम् आरब्धवान्, किन्तु 14 वर्षेषु महोदयेन अतीव सम्यक्तया भाषा प्रभुत्वं सम्पादितं वर्तते। महोदयः उत्तमः चिन्तकः अपि अस्ति। बहूनि व्याख्यानानि महोदयेन कृतानि सन्ति। अहं परिचय विस्तरात् इदानीं मम वचनानि समापयामि। परिचय विस्तरभयात् इदानीम् इदं कार्यं स्थगयामि। इदानीं अस्माकं सर्वेषां पक्षतः शिरीष महोदयं मान्यं प्रार्थये यत् सः स्वस्य व्याख्यानस्य आरम्भं करोतु। तस्य व्याख्यानस्य विषयः वर्तते कोरोना युद्ध प्रसंगे भारतीय संस्कृतेः प्रासंगिकता। शिरीष महोदयः कृपया। सुरवाणी संस्थायाः मान्यवर पदाधिकारिणः, सर्वे भगिन्यः बान्धवाश्च, मम नमस्कारः। अधुना सर्वेषां मनस्सु कोरोना विषयः एव अस्ति। कोरोना विरुद्धं युद्धे वयं सर्वे युद्धरताः स्मः। वस्तुतः एषः कालः बहु विचित्रः अस्ति। सर्वत्र बन्धनानि, मुखं बद्धं, गृहे वयं सर्वे बद्धाः, बहिर्गमनमपि अत्र न गन्तव्यं तत्र न गन्तव्यं, मध्ये अन्तरं रक्षणीयम्। एवं अस्माकं सर्वेषां स्थितिः अस्ति। न केवलं भारते, विश्वे अपि एतादृशी सर्वत्र स्थितिः अस्ति। वयं सर्वे जानीमः। तेन कारणेन वयं सर्वत्र अनुभवामः यत् गृहेषु, समाजे अपि मनसि महती आततिः अस्ति। गृहे वयं सर्वे एकत्र स्मः, तेन कश्चन आनन्दः अपि। परन्तु
बालकान् वयं वदामः बहिर्न गच्छन्तु, क्रीडनार्थं न गन्तव्यं। तेन कारणेन यद्यपि विरामकालः ते गृहे एव बद्धाः, तेन कारणेन ते अपि बालकाः अपि उद्दण्डाः जायमानाः। गृहे निरन्तरम् उपविश्य किं करणीयं, तेनापि काचित् मानसिकम् अस्वास्थ्यं जायमानमस्ति, असन्तुलनं जायमानमस्ति। बहिर्गत्वा यानि कार्याणि वयं कुर्वन्तः आस्म तानि तु अधुना न कुर्मः। तेन कारणेन अस्माकं विचित्रस्थितिः गृहे अपि जाता अस्ति। एषा या स्थितिः अस्ति, तदर्थं जनाः चिन्तयन्ति किं करणीयम्। पुनः एतदपि न ज्ञायते यत् कियान् कालः एतादृशः गच्छेत्। काचित् असहायावस्था अस्ति, अग्रे किं भविष्यति तदपि न ज्ञायते। प्रतिदिनं रुग्णानां संख्या वर्धते, बाधितानां संख्या वर्धते, मृत्योः संख्या वर्धते। एवं काचित् भीषणा भयप्रदा अपि स्थितिः अस्ति इति जनाः अनुभवन्ति। असहायावस्था, किं करणीयम्, अस्य उपायः कः इति अपि कदाचित् कोऽपि न जानाति। तेन कारणेन अस्माकं सम्पूर्णं जीवनम् एव परिवर्तितं वा इति भासते। इतोपि एकं दृश्यते यत् तेन कारणेन किमपि आत्मपरीक्षणमपि आरब्धमस्ति। मम एकं मित्रं, सः IT कम्पनी मध्ये कार्यं करोति। तस्य 4 वर्षीयः पुत्रः अस्ति। सः माम् उक्तवान्, मम पुत्रेण सह कदापि गत 4 वर्षेभ्यः अहम् एवं न भाषितवान्, कदापि तेन सह न क्रीडितवान्। आदिनं बहिर्कार्ये व्यग्रः। अधुना अहम् अनुभवामि मया बहु किमपि दोषः एव कृतः, अपराधः एव कृतः। एवं सः माम् उक्तवान्। एवं किञ्चित् आत्मावलोकनम्, आत्मपरीक्षणम् आरब्धमस्ति। वयं धनस्य पृष्ठतः स्मः, पदस्य पृष्ठतः स्मः, कीर्तेः पृष्ठतः धावन्तः स्मः, परन्तु अकस्मात् सर्वं क्षणिकं भासते। तेन किमर्थम् एतादृशम्, अस्माकं जीवनस्य कः अर्थः, किं करणीयम् इति विषये अपि जनाः अधुना आत्मपरीक्षणं कुर्वन्तः सन्ति। एतादृशी काचित् या स्थितिः अस्ति, तेन कारणेन न केवलं देशे, विश्वे अपि वयं पश्यन्तः स्मः यत् भारतीयसंस्कृतिः विषये महत् आकर्षणं जायमानमस्ति। इदानीं दिनद्वयात् प्राक् एव अस्माभिः कदाचित् वार्ता पठिता स्यात् यत् नेदरलैंड देशे ते अद्य तेषां सैन्यदलस्य आरक्षकाणां योगप्रात्यक्षिकाणि कुर्वन्तः सन्ति। तर्हि सैन्यदले योगविषयः तैः अनिवार्यः कृतः अस्ति। सैनिकानां शारीरिकं स्वास्थ्यं, मानसिकं स्वास्थ्यं, तस्य रक्षणार्थं योगः आवश्यकः इति अधुना विश्वे अपि जनाः चिन्तयन्तः सन्ति। गतसप्ताहे अपि वयं वार्तां श्रुतवन्तः। काचित् अमेरिका देशीया सांसद तुलसी गैम्बार्ड इति, सा तत्रस्थ छात्रान् उद्दिश्य भाषणं कृतवती यत् अस्मिन् करोना आपत् प्रसंगे मनसः सन्तुलनं रक्षितुं भवन्तः भगवद्गीतां पठन्तु, भगवद्गीताम् अवगच्छन्तु। इत्युक्ते गीतायाः आकर्षणमपि विश्वे अस्ति। कश्चन एकः मां दूरभाषां कृतवान्, मम मनसः सन्तुलनं रक्षितुम् अहं स्थितप्रज्ञः भवितुम् इच्छामि, तदर्थम् अहं संस्कृतं पठितुम् इच्छामि, गीतां पठितुम् इच्छामि, गीतायाः अवगमनार्थम् अहं संस्कृतं पठितुम् इच्छामि। एवं गीता विषये, योग विषये, आयुर्वेद विषये
महताप्रमाणेन आकर्षणं जायमानमस्ति। इंग्लैंड देशे मम एकं मित्रमस्ति, सः कैप्जेमिनी कंपनी मध्ये कार्यं करोति, IT कंपनी। सः माम् उक्तवान् तस्य मित्राणि अधुना गृहे प्रतिदिनं योगं कुर्वन्ति, इत्युक्ते आसनानि कुर्वन्ति, प्राणायामं कुर्वन्ति। अद्यापि प्रातः अस्माकं प्रधानमन्त्री महोदयः अपि भाषणे एतदेव उक्तवान्, अद्य योगदिनमस्ति, विश्वे सर्वत्र विश्वयोगदिननिमित्तं जनाः योगासनं कुर्वन्ति, प्राणायामं कुर्वन्ति। अस्मिन् आपत्काले अस्माकं शारीरिकं स्वास्थ्यं, अस्माकं मानसिकं धैर्यं, मानसिकं सन्तुलनम्, एतयोः रक्षणार्थं योगस्य, प्राणायामस्य कियती आवश्यकता अस्ति, अद्य अस्माकं प्रधानमन्त्री अपि तदेव उक्तवान्। अतः भारतीय संस्कृतिं प्रति जनानां महता प्रमाणेन आकर्षणं जायमानमस्ति। जनाः पुनर्चिन्तनं कुर्वन्तः सन्ति। अस्माकं जीवनं तु अधुना तु सर्वत्र काचित् एका भिन्ना एव जीवनशैली अस्माभिः अङ्गीकृता अस्ति। अतः तेन कारणेन पुनर्चिन्तनम् अस्माकं जीवनशैली विषये, अस्माकं पद्धति विषये अधुना सर्वत्र आरब्धम् इति दृश्यते। मनसः सन्तुलनं कथं करणीयं? मनः तु अतीव चञ्चलम् इति वयम् अनुभवन्तः स्मः। क्षणे क्षणे क्रोधः जायते। तर्हि एवं कथं करणीयं? वस्तुतः एषः एव प्रश्नः अर्जुनस्य अस्ति। गीतायाम् अर्जुनः श्रीकृष्णम् एतम् एव प्रश्नं पृच्छति। सः पृच्छति, चञ्चलं हि मनः कृष्ण, प्रमाथि बलवदृढं, तस्याहं निग्रहं मन्ये, वायोरिव सुदुष्करम्। मनः अतीव प्रमाथि अस्ति, अतीव उद्दण्डम् अस्ति, बलवत् अस्ति, तद् न शृणोति एव। तर्हि तस्य नियन्त्रणं कदाचित् वायोः नियन्त्रणस्य अपेक्षया अपि दुष्करम् इति अर्जुनः पृच्छति। श्रीकृष्णः अपि तत् अङ्गीकरोति। सः वदति सत्यं, मनसः एतादृशं सन्तुलनं, मनसः नियन्त्रणम् अतीव कठिनं, परन्तु सः वदति, उपायमपि वदति, अभ्यासेन तु वैराग्येण, अभ्यासेन वैराग्येण एतत् कर्तुं शक्यते इति सः वदति। अभ्यासः आवश्यकः। यदि सम्यक् अभ्यासं वयं कुर्मः तर्हि एतत् शक्यते। मनसः नियन्त्रणमपि वयं कर्तुं शक्नुमः। तर्हि कः अभ्यासः, कथं करणीयः? तद्विषये गीतायां श्रीकृष्णः वदति, अभ्यासः करणीयः चेत् शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः, नात्युच्छ्रितं नातिनीचं, चैलाजिनकुशोत्तरम्। शुचौ देशे, पवित्रदेशे सम्यक् आसनं वयं कुर्मः। शैलाजिनकुशोत्तरं, वयं कुश अग्रे उपरि चैल वस्त्रं, प्रथमं तृणासनम्, अनन्तरं अजिनम्, अनन्तरं वस्त्रम् एवं संस्थाप्य वयम् उपविशामः। कथम् उपविशामः? समं काय शिरोग्रीवम् धारयन्नचलं स्थिरम्। अस्माकं शिरः, अस्माकं ग्रीवा, अस्माकं पृष्ठः समतलं भवतु। एवं प्रकारेण वयम् उपविशामः। समं काय शिरोग्रीवम् धारयन् अचलं स्थिरं, सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चान् अवलोकय। अर्धोन्मिलिते नेत्रे एवं प्रकारेण वयम् उपविशामः। तेन तत्र किं कुर्मः? तर्हि उपविश्यासने युञ्जात् योगम् आत्मविशुद्धये। आत्मविशुद्धिं, मनसः शुद्धिं कर्तुं वयं शान्ततया आत्मपरीक्षणं कुर्मः। श्वासोच्छ्वासयोः परीक्षणं कुर्मः, निरीक्षणं कुर्मः। मनसः सन्तुलनं, मनसः परीक्षणं कुर्मः, निरीक्षणं कुर्मः। एवं कथम् अभ्यासः करणीयः? एवं यदि वयम् अभ्यासं कुर्मः, प्रतिदिनं कुर्मः, शनैः शनैः वयं मनसः अपि नियन्त्रणं कर्तुं शक्नुमः इति भगवान् श्रीकृष्णः गीतायाम् अर्जुनम् उपदिशति। वस्तुतः युद्धकाले सः उपदिशन् अस्ति। अर्जुनस्य या दुरवस्था जाता, तस्य हस्तात् गाण्डीवं गलितं, शरीरे कम्पः जातः, तस्य नैराश्यम् आगतम्। एतादृशी स्थितिः युद्धप्रसङ्गे आगता।
तां सः बोधयन् अस्ति। सः वदति एवं यदि वयम् अभ्यासं कुर्मः एवं शक्यते। तदर्थं वैराग्यमपि अपेक्षितं। तर्हि वैराग्यम् इत्युक्ते किं? सः बोधयति अस्माकं मनसि निरन्तरम् इच्छायाः प्रवर्तनं भवति, निरन्तरम् इच्छायाः उद्गमनं भवति। एका इच्छा नश्यते, अन्या आगच्छति। प्रतिक्षणं वयम् इच्छामः, किमपि किमपि इच्छामः, एतदावश्यकं तदावश्यकं। कः वदति? काम एष क्रोध एष। यदि काचित् इच्छा भवति एतद् आवश्यकं, काचित् इच्छा भवति एतद् न आवश्यकं, न मास्तु, कामः भवति, क्रोधः। काम क्रोधाभ्यां वयं सर्वे बद्धाः स्मः। परन्तु एषः कामः, एषः क्रोधः एव अस्माकं शत्रुः अस्ति। काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्धेयनम् इह वैरिणम्। एतौ द्वौ भवान् वैरी इति चिन्तयतु, शत्रु इति चिन्तयतु। एवं सः वदति। कारणं यदि वयम् अस्माकं कामनानां नियन्त्रणं न कुर्मः तर्हि अस्माकं दुरवस्था भवति। कथं भवति? अत्यन्तं समीचीनरीत्या भगवान् श्रीकृष्णः तस्य वर्णनं करोति। सः कथयति ध्यायते विषयान् पुंसः संगस्ते शूपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् विनश्यति। यदि मनुष्यः विषयाणाम् एव चिन्तनं करोति, ध्यायते विषयान् पुंसः, स्वाभाविकं मनसः सङ्गः भवति, मनसि तदेव चिन्तनं पुनः पुनः आगच्छति। संगात् संजायते कामः। परन्तु सर्वाः इच्छा तु पूर्णा न भवितुमर्हति। तेन क्रोधः क्रोधः कामात् क्रोधः जायते, क्रोधात् सम्मोहः मूढत्वं भवति। क्रोधकारणे वयं न अवगच्छामः अहं कः अस्मि, कथं व्यवहरामि। क्रोधेन किं भवति? अस्माकं सर्वेषां प्रतिदिनम् अनुभवः अस्ति। तर्हि कामात् क्रोधोऽपि जायते, क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशः, स्मृतिभ्रंशात् बुद्धिनाशः, बुद्धिनाशस्य परिणामः वयं सर्वे दुःखे पतामः। एतादृशी एव दुरवस्था भवति। अतः अस्माकं कामकारणेन क्रोधकारणेन अस्माकं दुर्दशा या भवति तथा सरणी एव भगवान् गीतायां कथयति। अतः तदर्थं कः उपायः? तदर्थं भगवान् वदति भवान् योगी भव, भवान् भक्तः भव, भवान् गुणातीतः भवतु। एवं सा कथयति। तर्हि एवं कथं करणीयं? कर्म तु आवश्यकं, कर्म विना तु भवान् स्थातुं न शक्नोति। तर्हि एवं मनस्थितिं रक्षयित्वा भवान् कर्म करोतु। कर्म कथं करणीयं? कर्मणि एव तव अधिकारः। भवान् कर्म कर्तुं शक्नोति, कर्म विना स्थातुं न शक्नोति। कर्मण्येव अधिकारस्ति मा फलेषु कदाचन, परन्तु कर्मफलं भवतः हस्ते नास्ति। कर्मफले तु बह्व्यः शक्तयः कार्यं कुर्वन्ति, अतः कर्मफलं भवतः हस्ते नास्ति। अतः कर्मणि एव तव अधिकारः मा फलेषु कदाचन मा कर्मफल हेतु। कर्मफलस्य किमपि हेतु मनसि भवता प्रयोजनं मास्तु। तथैव तेन कारणेन भवान् कर्म न करणीयम् अथवा दुष्कर्म करणीयम् इति अपि न चिन्तयतु, कर्तव्यं करोतु। अस्मिन् प्रसंगे भवता युद्धं करणीयं, परन्तु युद्धं कथं करणीयं? सः वदति युद्धस्व विगतज्वरः, युद्धस्व विगतज्वरः। युद्धं करोतु परन्तु ज्वरः मास्तु, आवेगः मास्तु। ज्वरेण विना युद्धं करोतु। अस्मिन् करोना प्रसंगे अपि मनसि आततिः मास्तु, ज्वरेण विना युद्धं कुर्वन्तु। तर्हि तत् कथं करणीयम् इति एव गीतायां भगवान् उपदिशति। सः वदति युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति। अस्माकम् आहारः अस्माकं विहारः कथं भवेत्? युक्तः।
अस्माकं निद्रा अस्माकं जागरणं नियतं भवेत्। एवं यदि भवान् करोति भवतः योगः नाशं करोति। एवं गीतायाम् अस्मिन् विषये बहु विस्तरेण विविध प्रकारेण सूक्ष्मतया भगवान् श्रीकृष्णः अस्मान् बोधयति। शाश्वतं सत्यमपि वदति। ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि माया। भवता अंतःकरणे यत् परमतत्त्व विद्यते, यः ईश्वरः विद्यते, सः एव ईश्वरः जले स्थले काष्ठे पाषाणे सः एव अस्ति। अतः भवतः हृदये अपि सः एव अस्ति। अतः सः सर्वं चालयन् अस्ति इति भवान् अवगच्छतु। एवं मनसि निधाय भवान् शान्ततया कर्तव्यम् आचरतु इति भगवतः श्रीकृष्णस्य यः उपदेशः वर्तमानसन्दर्भे सः अपि अत्यन्तं महत्त्वपूर्णः अस्ति। अतः तस्य आचरणं साम्प्रतम् अस्माकं कृते अपि लाभाय अस्ति। वयं सर्वे जानीमः गीतायाः माहात्म्यम्। अल्बर्ट् ऐन्स्टैन् सदृशः वैज्ञानिकः तस्यापि भगवद्गीतायाः आकर्षणमस्ति। अस्माकं पूर्वराष्ट्रपति अब्दुल् कलां महोदयः अपि प्रतिदिनं गीतां पठति स्म इति वयं तस्य चरित्रे पश्यामः। शोपेन्हावर् सदृशः सः अणुवैज्ञानिकः यदा प्रथमम् अणुस्फोटं सः दृष्टवान्, तस्य यः अग्नितेजः दृष्टवान्, तदा तस्य मुखात् शब्दः आगतः, दिवि सूर्यसहस्रस्य भवेत् युगपदुत्थिता यदि वा सदृशी सा स्यात् भासस्तस्य महात्मना इति श्लोकः तस्य मुखात् आगतः। इत्युक्ते गीतां सः जानाति स्म। अतः एतादृशः वैज्ञानिकाः अपि गीतां पठन्ति। वर्तमानसन्दर्भे अपि गीता अस्माकं कृते अतीव सहाय्यभूतः ग्रन्थः अस्ति। लघुग्रन्थः, वयं जानीमः सर्वे। विनोबाजी तु वदति की गीता ही माऊली माझी, तिचा मी बाळ नेणता पडता रडता घेई उचलोदी कडेकडे। तरी अहं गीता मम माता इव अस्ति, अहं शिशुः। एवं भगवद्गीता विषये सर्वे महापुरुषाः अपि कथयन्ति। अहं मन्ये गीता अस्माकं कृते वर्तमानसन्दर्भे अतीव उपयुक्ता अस्ति। तथैव योगविषये अपि तथैव अस्ति। गीतायां तु कृष्णः वदति एव योगी भवतु इति। अथवा क्षम्यताम्, वर्तमान संदर्भे अपि क्षम्यतां कश्चन खण्डः जातः। तर्हि वर्तमान सन्दर्भे यथा गीतायाः आकर्षणमस्ति तथैव योगस्य आकर्षणमस्ति। विश्वे अपि अधुना वयम् अद्य दृष्टवन्तः सर्वत्र योगस्य आचरणं कुर्वन्ति जनाः। सामान्यतः जनाः चिन्तयन्ति योग इत्युक्ते आसनं प्राणायामः च। परन्तु योग इत्युक्ते केवलम् आसनानि केवलं प्राणायामः इति न। योग इत्युक्ते अष्टाङ्गयोगः भवति। आसनं तु तृतीयं सोपानम्। अष्टाङ्गयोगेषु प्रथमं सोपानम् अस्ति यमः। यमः, नियमः, अनन्तरम् आसनम्, अनन्तरं प्राणायामः, अनन्तरं प्रत्याहारः, अनन्तरं धारणा, अनन्तरं ध्यानम्, अनन्तरं समाधि। ते अष्टमं सोपानं समाधि। समाधि इत्युक्ते आत्यन्तिकी आनन्दावस्था। परन्तु तदर्थं यमानाम् आचरणं। यम इत्युक्ते किम्? नियमः इत्युक्ते किम्? एतस्यापि बोधनम् आवश्यकम्। आसनानामपि पातञ्जलयोगदर्शने आसनविषये त्रीणि सूत्राणि सन्ति। स्थिरं सुखम् आसनम्। आसनं कथं भवेत्? स्थिरं भवेत्, सुखपूर्णा स्थितिः भवेत्, तदा एव तत् आसनं सिद्ध्यति। अनन्तरं सः द्वितीयं सूत्रमस्ति प्रयत्नशैथिल्यात् अनन्तसमापत्तिभ्याम्।
तत्र प्रयत्नस्य शैथिल्यम् आवश्यकम् इत्युक्ते शरीरं शिथिलम् आवश्यकम् तणावपूर्ण भारपूर्ण मानसिकता न आवश्यकी अनन्तरम् अनन्तसमापत्तिभ्यां मनसि ध्यानम् आकाशस्य ईश्वरस्य एवम् एतादृशं भवेत् तेन द्वन्द्वान् अभिघातः शीत उष्ण सुख दुःख एतयोः द्वन्द्वयोः वयं निराकरणं कर्तुं शक्नुमः तेन एव द्वन्द्वान् अभिघातः तदर्थं पूर्वतनं यत् सोपानमस्ति यमः यम इत्युक्ते किं पञ्चयमः कथिताः सन्ति पतञ्जलिमुनिना यमाः सन्ति अहिंसा सत्य अस्तेय ब्रह्मचर्य अपरिग्रह एते यमाः सन्ति एतेषां विषये अतीव विस्तरेण विवेचनम् अस्माकं शास्त्रग्रन्थेषु अस्ति नैके ग्रन्थाः सन्ति अहिंसा इत्युक्ते हिंसा न करणीया शारीरिकी न मानसिकी न वाण्या अपि न कस्यापि पीडादानम् इति अहिंसा एव तन्न करणीयं परन्तु तदर्थं विस्तरेण चर्चा अस्ति मनसि कदाचित् प्रश्नः उदेति यद् अधुना चीनदेशः आक्रमणं करोति अस्माकं सैनिकाः तान् मारयेयुः वा न तर्हि अवश्यं मारयेयुः यदि देशार्थं लोककल्याणार्थं जनहितार्थं हिंसा भवति सा हिंसा न वैद्यः अपि शल्यक्रियां करोति सा हिंसा एव परन्तु तत्तु आरोग्यार्थं तद् आवश्यकी एव अतः एतादृशम् अतीव सूक्ष्मं चिन्तनम् अस्माकं ग्रन्थेषु अस्ति सत्यविषये अपि तथैव अतः अहिंसा सत्य अस्तेय अस्तेय इत्युक्ते अन्यस्य कस्यापि वस्तु मया न स्वीकरणीयं ब्रह्मचर्य ईश्वरे एव मनः लग्नं भवेत् अपरिग्रह संग्रहः कियान् करणीयः यावद् आवश्यकं तावान् एव अधिकः संग्रहः दुःखकारं भवति अतः अपरिग्रहः तथैव शौच नियमाः सन्ति पञ्च शौच शुचि स्वच्छता आवश्यकी तद्विषये अधुना तु महती चर्चा अस्ति कोरोना विषये याः सूचनाः अधुना वयं शृण्वन्तः स्मः तत्र शौच इति मुख्यः विषयः अस्ति अस्माकं हस्तः क्षालनीयः हस्तौ कथं क्षालनीयौ तस्य विवरणं विस्तरेण सूचना भवति निरन्तरं हस्तक्षालनम् आवश्यकं कुत्रापि स्पर्शः न करणीयः स्वशरीरे अपि स्पर्शः न करणीयः तर्हि तत्र शौच इत्युक्ते किं तर्हि शौचात् स्वाङ्गजुगुप्सि परैर् असंसर्गः इति शौचस्य विश्लेषणमस्ति सूत्रमस्ति तर्हि स्वाङ्गजुगुप्सा स्वशरीरविषये अपि जुगुप्सा भवति तिरस्कारः भवति तर्हि स्वशरीरस्यापि स्पर्शः संयतरूपेण करणीयः यदा अतीव आवश्यकः तदा एव करणीयः अन्येषाम् अन्तरं रक्षणीयं तदा एव शौचं भवति अतः शौचं परन्तु तत्रापि तस्य अर्थः अन्येषां द्वेषः करणीयः इति न स्पर्शः न करणीयः इत्युक्ते अन्येषां द्वेषः नास्ति अतः सा स्वच्छता अस्ति सर्वेषां विषये मैत्रभावः अपि आवश्यकः एव अतः एतादृशः नियमानां विषये शौच सन्तोषः शौच संतोष स्वाध्याय ईश्वर प्रणिधान एते सर्वे तपः एते सर्वे नियमाः सन्ति अतः यमानाम् आचरणं नियमानाम् आचरणम् एवं प्रकारेण यदि वयम् आसनम् अग्रे कुर्मः प्राणायामं कुर्मः तेन एव इन्द्रियाणां निग्रहणं प्रत्याहारः तेन एव धारणा मनसः एकाग्रता ध्यानम् ईश्वरेण सह तद्रूपता तेन समाधि तेन अत्यन्तिकम् आनन्दः एवं स्थितिं वयं प्राप्तुं शक्नुमः अतः योगस्य आचरणम् इति अस्माकं जीवनशैली आसीत् भारतीय जीवनशैली कथं भवेत् तद्विषये वयं बहु किमपि अस्माकं शास्त्रग्रन्थेषु पठामः आयुर्वेदे अपि तद्विषये विस्तरेण विवरणमस्ति अस्माकं दिनचर्या कथं भवेत् अस्माकं ऋतुचर्या कथं भवेत् अस्माकं दिनचर्या ब्राह्ममुहूर्ते उत्तिष्ठेत इति वयं पठामः तेन किं भवति स्वाभाविकं वयं जानीमः उत्साहः भवति मनसः एकाग्रता भवति एवं लघु लघु विषयेषु अतीव सूक्ष्मतराः सूचनाः अपि आयुर्वेदेषु सन्ति अस्माकं दिनचर्या विषये कथं भोजनं करणीयं कदा करणीयं जलं कथं पातव्यम्
एवम् अतीव सूक्ष्म विवेचनं वयं तत्र पश्यामः। नित्यं हिताहार विहार सेवी समीक्षकारी विषयेष्वसक्तः दाता समसत्य परक्षमावान आप्तोपसेवी च भवत्य अरोगः। अरोगः कथं भवेत्, रोगविहीना जना कथं भवेत्। तर्हि अष्टांग हृदय इति यः ग्रन्थः अस्ति आयुर्वेदस्य, तत्र ऋषिः लिखति नित्यं हिताहार विहार सेवी। हितकरः आहारः, विहारः अपि तादृशः भवेत्। एवं समीक्षां कृत्वा विवेचनं कृत्वा किं योग्यं किम् अयोग्यम् एतत् विचिन्त्य अस्माकं व्यवहारः यदा भवति तदा एव वयम् आरोग्यं प्राप्नुमः। एतादृशं तदर्थं नैकैः प्रयोगैः या सिद्धाः नियमाः अनुभवाः तत्र लिखिताः सन्ति, परन्तु अधुना वयं तत्र सर्वत्र अस्माकं दुर्लक्षमेव। जलं कथं पातव्यम्, आयुर्वेदे ते लिखन्ति अजीर्णे भेषजं वारि जीर्णे वारि बलप्रदं भोजने च अमृतं वारि भोजनान्ते विषप्रदम्। अजीर्णे भेषजं वारि, यदा अजीर्णं भवति, वयम् अधिकं खादामः अजीर्णं भवति एव, तर्हि अजीर्णे भेषजम्, अजीर्णं यदा भवति तदा किमपि न खादामः, केवलं जलं पिबामः, तर्हि तद् औषधं भवति। परन्तु तदेव जलं जीर्णे वारि बलप्रदं, यदा अन्नं जीर्णं भवति, भोजनानन्तरं घण्टात्रयानन्तरं तद् जीर्णं भवति, तदनन्तरं जलं पिबामः, तद् बलप्रदं भवति, बलवर्धनं भवति, शक्तिवर्धकं भवति। परन्तु यदि भोजने पिबामः, भोजनं कुर्वन्तः यदि वयं मध्ये मध्ये किञ्चित् जलं पिबामः तर्हि तत् अमृतं भवति, स्वादुकरं भोजनं भवति। परन्तु भोजनानन्तरम् अनुक्षणं पिबामः तर्हि तद् विषप्रदम्। एवं बहुविधप्रकारेण अस्माकं ग्रन्थेषु आयुर्वेदग्रन्थेषु अस्माकं दिनचर्या कथं भवेत्, ऋतुचर्या कथं भवेत्। षड् ऋतवः सन्ति वयं जानीमः। तर्हि यदा ऋतुः परिवर्तते, निसर्गः परिवर्तते, तर्हि स्वाभाविकं शरीरे अपि परिवर्तनं भवति एव। अतः यदा ऋतुपरिवर्तनं भवति तदा अस्माकं जीवनशैली अपि परिवर्तनीया। यथा वयं पश्यामः यत् यदा शिशिर ऋतुः भवति तदा हेमन्त ऋतौ अथवा शिशिर ऋतौ मधुरं भोक्तव्यं, स्नेहपूर्णं भोक्तव्यं। परन्तु अग्रे वसन्तः भवति, ग्रीष्म ऋतुः भवति, वसन्तः भवति, तदा उष्णं भोक्तव्यं, तदा शीतं न भोक्तव्यं, तदा तिक्तं भोक्तव्यम्। एवं आयुर्वेदः कथयति। तर्हि एवं कथम् अस्माभिः भोजनं करणीयं, कथम् अस्माभिः जलं पातव्यम्, अस्माकं ऋतुचर्या कथं भवेत्। प्रतिवर्षं चैत्रमासे, श्रावणमासे, भाद्रपदमासे एतेषु मासेषु शरीरस्य शुद्धिक्रिया करणीयम् इति कथितमस्ति। तत्र वमनं वा बस्ति वा भिन्नभिन्नप्रकारेण शरीरशुद्धिः भवति। परन्तु एवं यदि वयं ऋतुचर्यां कुर्मः अस्माकम् आवर्षं जीवनं सुखकरं भवति, शरीरं स्वस्थं भवति। यथा कालिदासः वदति शरीरमाद्यं खलु धर्मसाधनम् इति कालिदासः वदति। तर्हि शरीरं धर्मसाधनं, शरीरस्य रक्षणं, स्वास्थ्यरक्षणम् अतीव आवश्यकं। तर्हि तदर्थम् अस्माकं जीवनशैली कथं भवेत् एतस्य यद् विवेचनम् अस्माकं शास्त्रीयग्रन्थेषु वर्तते, अस्माभिः तद्विषये चिन्तनीयं, पुनर्चिन्तनम् आवश्यकं। वर्तमानसन्दर्भे अधुना या जीवनशैली आगता अस्ति, नवनवीनतन्त्राणां कारणेन अस्माकं जीवनशैली परिवर्तिता अस्ति। अतः अस्यां जीवनशैल्याम् अस्माकं शास्त्रग्रन्थेषु यद् लिखितम् अस्ति तस्य आचरणं कथं शक्यते, कुत्र शक्यते, कदा शक्यते, अस्मिन् विषये अस्माभिः पुनर्चिन्तनं करणीयम्। प्रयोगान् कृत्वा तद्विषये अस्माभिः निश्चेतव्यम् यत् वयं यदि अस्माकं ऋषिभिः मुनिभिः विकसिता या जीवनशैली तस्याः जीवनशैल्याः यदि अनुसरणं कुर्मः तर्हि वर्तमानप्रसङ्गे, करोनाप्रसङ्गे न केवलं शाश्वत अपि अस्माकं जीवनं
सुखकरं भवेत्। अतः अस्माकं या जीवनशैली अस्ति, भारतीया जीवनशैली अस्ति, तत्र जीवनस्यापि चिन्तनम् अस्ति। तत्र यथा कालिदासः राज्ञां विषये वदति, रघुवंशे विविधाः ये राजानः आसन्, प्रभु रामचन्द्रस्य वा नैके राजाः, तेषां सः वर्णनं करोति। तेषां जीवनशैली कथमासीत्? कालिदासः वर्णयति, शैशवे भ्यस्तविद्यानां, शैशवे यदा ते बाल्यकाले विद्यानाम् अभ्यासं कुर्वन्ति स्म, शैशवे भ्यस्तविद्यानां, यौवने विषयैषिणां, वार्धके मुनिवृत्तीनां, योगेनान्ते तनुत्यजाम्, एतादृशाः ते राजानः आसन्। तर्हि ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः, अनन्तरं सन्न्यासाश्रमः इति अस्माकं जीवनस्य विभाजनम् अपि यथा आसीत्, वर्तमानसन्दर्भे तस्य आचरणं कथं भवितुम् अर्हति? अस्माकं कुटुम्बसंस्थायाम् अपि अधुना कदाचित् कुटुम्बसंस्था अस्माकं भारतीयसंस्कृत्याः वैशिष्ट्यं, परन्तु सा संस्था अपि अधुना विचलिता जायमाना अस्ति। अतः अस्माकं कुटुम्बव्यवस्था कथं भवेत्, अस्माकं परस्परसम्बन्धाः कथं भवेयुः, तदर्थम् अस्माकं भारतीयजीवनशैल्यां यथा चिन्तनं कृतमस्ति, तस्य चिन्तनस्य साम्प्रतं महती आवश्यकता अस्ति। सम्पूर्णं विश्वमपि तदर्थं चिन्तयत् अस्ति। अतः अहं मन्ये तद्विषये अस्माभिः अपि चिन्तनीयम्। अतः अस्माकं पुरुषार्थः तत्रैव अस्ति। यथा पुरुषार्थविषये, पुरुषार्थस्य चतुर्विधपुरुषस्वरूपम् अस्माकं ऋषिभिः मुनिभिः कथितमस्ति। अस्माकं जीवनलक्ष्यं किम्, किमर्थं वयं जीवामः? तर्हि अस्माकं जीवनलक्ष्यमस्ति, अर्थः अपि पुरुषार्थः। धनप्राप्तिः इति पुरुषार्थः अस्ति एव, कामतृप्ति, अस्माकं इच्छानां तृप्ति इति अपि पुरुषार्थः अस्ति, परन्तु तस्य संयमनम् आवश्यकं, तद् धर्मस्य प्रकाशः। यदि सर्वेषां सुखं भवति तर्हि मम अपि सुखं भवति। अतः धर्मस्य विचारः, धर्म इत्युक्ते धारणां करोति सा धर्म, समाजे सर्वेषां धारणां करोति सः धर्म, कुटुम्बे सर्वेषां धारणां करोति सा कुटुम्बधर्म। तर्हि धर्मस्य प्रकाशे यदि वयम् अर्थार्जनं कुर्मः, अर्थस्य पृष्ठतः धावामः, इच्छा तृप्त्यर्थं धावामः, तर्हि तद् योग्यं। परन्तु सर्व इच्छातः अस्माकं निष्क्रमणमपि आवश्यकम्। अतः मोक्षः, तर्हि मोक्षः अपि चतुर्थः परमपुरुषार्थः अस्ति। अतः धर्म, अर्थ, काम, मोक्ष इति पुरुषार्थस्य अपि चतुर्विधं स्वरूपम् अस्ति। अतः एतादृशं सम्यक् परिपूर्णं चिन्तनम् अस्माकं जीवनविषये अस्माकं ऋषिभिः मुनिभिः कृतमस्ति। वस्तुतः एतत् सर्वं चिन्तनं संस्कृतभाषायामेव अस्ति। उपनिषद्ग्रन्थाः भवन्तु, गीतासदृशाः भवन्तु, रामायणं मूलतः, महाभारतम्, एते सर्वे ग्रन्थाः मूलतः संस्कृतेन एव सन्ति। अतः संस्कृतप्रेमिणः, संस्कृतजनाः, सुरवाणी सदृशाः संस्कृतसंस्थाः, अहं मन्ये एतेषां दायित्वम् अधुना अधिकम् अस्ति। वयं सम्यक् संस्कृतं पठामः, संस्कृतं पाठयामः, जनाः संस्कृतम् अवगच्छेयुः, तेन कारणेन भारतीयजीवनशैलीमपि अवगच्छेयुः। तस्याः आचरणेन वयं अहं मन्ये एतादृशं सुखं प्राप्तुं शक्नुमः, अस्मिन् युद्धप्रसङ्गे वयं विजयं प्राप्तुं शक्नुमः। अतः वर्तमानसन्दर्भे अस्माकं भारतीयजीवनशैल्याः, भारतीयचिन्तनस्य, अस्माकं ऋषिभिः मुनिभिः कृतस्य चिन्तनस्य आत्यन्तिकी प्रासङ्गिकता अस्ति। अतः अस्मिन् सन्दर्भे अहं मन्ये सुरवाणी संस्था अस्मिन् विषये चिन्तयति इति अतीव आनन्दस्य विषयः। संस्कृतसंस्थाः अस्मिन् विषये अवश्यं चिन्तयेयुः। संस्कृतजनाः अपि संस्कृते यत् विद्यमानं ज्ञानमस्ति तद् ज्ञानं सर्वेषां कृते ते अपि सर्वान् बोधयेयुः। अतः तदर्थम् अहं संस्कृतजनान्, संस्कृत
प्रेमिजनान् अहं शुभाशयान् ददामि। वस्तुतः एतादृशं यद् दायित्वम् अस्माकम् उपरि आगतमस्ति, वस्तुतः विश्वस्य कृते जगतः हिताय अस्ति तत्। अतः यथा आत्मनो मोक्षाय जगद्हिताय च यथा स्वामी विवेकानन्दः उक्तवान्, तथैव एतादृशं कार्यम् अस्माकं सर्वेषां कृते अत्यन्तम् आवश्यकमस्ति। अतः कर्तव्यभावनया वयं सर्वे अस्मिन् कार्ये संलग्नाः भवामः। अहं मन्ये तदर्थं सर्वेभ्यः शुभाशयान् दत्वा अहम् अत्र विरमामि। अहं मन्ये कश्चन कालः अद्यापि अस्ति। यदि अस्मिन् विषये भवन्तः अपि सर्वे चिन्तयन्ति एव, अतः भवतामपि किमपि चिन्तनं यदि अस्ति तर्हि अवश्यं भवन्तः अपि उपस्थापयन्तु। संस्कृतेन अपि भवितुमर्हति, अथवा ये मराठीभाषया अपि वक्तुम् इच्छन्ति ते मराठीभाषया अपि अवश्यं वदन्तु। धन्यवाद शिरीष महोदय। नीरज महोदय अग्रे मार्गदर्शनं करोतु। यदि कोऽपि किमपि प्रष्टुम् इच्छति तर्हि अवश्यं, अथवा किमपि यदि वक्तुम् इच्छति तदपि वदेयुः। काही शंका असेल तरी आपण विचारू शकतो। 5 मिनिटं थांबू आपण त्यासाठी। मला असं वाटतंय मी पूर्णतः संस्कृतमध्येच बोललो, कारण ही सुरवाणी संस्था आहे आणि आपण सगळे संस्कृत प्रेमी आहात। संस्कृत किती सोपी आहे आणि सहजगत्या आपण समजू शकतो हे आपल्या लक्षात यावं म्हणून मी संस्कृतमध्येच विषय मांडण्याचा प्रयत्न केला। पण आजच्या संदर्भामध्ये या सगळ्या कोरोनाच्या आपत्काळामध्ये योगाविषयी, भगवद्गीतेविषयी, आयुर्वेदाविषयी सगळ्या जगात खूप मोठ्या प्रमाणावर आकर्षण निर्माण झालेलं आहे आणि ह्यामध्ये असलेलं जे सगळं ज्ञानभंडार आहे ते लोकांना सांगण्याची जबाबदारी संस्कृत जणांच्या मंडळींचीच आहे। त्यामुळे जे चांगल्या पद्धतीने संस्कृत जाणतात त्यांनी या बाबतीत पुढे आलं पाहिजे असं मला वाटतं आणि सगळ्या संस्कृत प्रेमींनी एकत्र येऊन या ग्रंथांमध्ये जे आहे ते सगळ्या लोकांना सांगितलं पाहिजे। आपण आपल्या स्वतःच्या जीवनात आचरलं पाहिजे, आपल्या कुटुंबामध्ये आचरलं पाहिजे आणि लोकांनाही समजावून सांगितलं पाहिजे। कारण हा आत्ताचा जो काळ आहे हा युद्धकाळ मोठा भीषण आहे। सगळ्यांनी मिळून प्रयत्न केले तरच या संकटातून आपण बाहेर येऊ शकतो आणि म्हणून सगळ्या संस्कृत प्रेमींनी या युद्धामध्ये सैनिक म्हणून पुढे आलं पाहिजे असं मला वाटतं। ते मी आपल्या समोर थोडक्यात संस्कृतमध्ये मांडण्याचा प्रयत्न केलाय। आपणही आपले विचार या संदर्भात मांडले। इथे काहींनी प्रश्न विचारलाय माझ्याशी संपर्क कसा करावा या संदर्भात। तर माझा क्रमांक आहे 9325 00 5706 9325 00 5706 या क्रमांकावर मी उपलब्ध आहे। नमस्ते महोदय। नमस्कार शिरीष महोदय सर। हा नमस्कार। तुम्ही जी माहिती दिली ती खरोखरच खूपच उत्कृष्ट आहे पण समजून त्यामुळे खूपच छान वाटलंय आजचं व्याख्यान जे आहे ते। आणि असंच जर तुम्हाला घेण्यासाठी संधी जर मिळाली पुढे तर तुम्ही छान वाटलंय। हो धन्यवाद। नाही पण हे आपण सगळ्यांनी मिळून केलं पाहिजे। हा विचार सगळ्यांनी मिळून पुढे नेला पाहिजे। बरोबर, धन्यवाद। नमो नमः महोदय। कोरोना विषये आधुनिक वैद्यकशास्त्रे इदानीं पर्यंतं प्रतिरक्षा लस ज्याला आपण म्हणतो मराठीत
उपलब्धा नास्ति आधुनिकवैद्यकशास्त्रे, किन्तु आयुर्वेदे केचन जनाः प्रयोगं कुर्वन्ति, तैः किमपि साधितमपि अस्ति, तर्हि ते प्रयोगाः अग्रे नेतव्याः इति एव अस्माकं कर्तव्यमस्ति इति मन्ये अहम्। यदि एतादृशाः प्रयोगाः यत्र कुत्रापि जाताः सन्ति तर्हि अधुना आयुष मन्त्रालये ते अपि चिन्तयन्तः सन्ति, तत्र ते अवश्यं प्रेषयेयुः। यतोहि आयुष मन्त्रालयद्वारा अपि आयुर्वेद विषये काश्चन सूचनाः आगताः सन्ति, तत्रापि आयुर्वेदवैद्याः तत्र सन्ति, ते अपि अस्मिन् विषये प्रयत्नरताः सन्ति। यदि केनापि सफलः प्रयोगः कृतः अस्ति तर्हि सः महोदय अवश्यं तत्र प्रेषयेत्। अतीव लाभाय अतीव आवश्यकमपि अस्ति। इतोपि अजून कोणाला काही शंका असेल, विचारायची असेल तर, नाहीतर मग आपण पुढे जाऊया. ऋतुजा वेलणकर महोदया, ऋतुजा वेलणकर महोदया कृपया. हा, ऋतुजा भगिनी वदतु. ऋतुजा भगिनी वदतु भवती. अन्म्यूट् अस्ति भवती, भाषणं करोतु, अग्रे वदतु. ऋतुजा महोदय. श्रूयते वा? हा, श्रूयते, वदतु शीघ्रं. तत् किमपि कार्यक्रमस्य प्रारम्भे एव यद् मम कार्यमासीत्, किन्तु किमपि कारणवशात् न शक्यम् अभवत्, तदधुना परिचयं कारयामि। दूरवाणी ज्ञानमन्दिर संस्कृतभाषा प्रसारिणी सभायाः ठाणेनगरस्थिता प्रख्याता सर्वश्रुता पाठशाला अस्ति। अस्याः पाठशालायाः स्थापना आगस्ट् मासस्य 8 ख्रीष्टाब्दे संस्कृतप्रेमेण कई रघुनाथ पराशकर महाभारतं कृता। पाठशालायां गर्भसंस्कारः, शिशूनां कृते बालसंस्कारवर्गः, पौरोहित्यवर्गः, परीक्षा, सम्भाषणवर्गः, प्रशिक्षणवर्गः इत्यादयः बहवः उपक्रमाः अस्माभिः चालिताः, तथा च अधुना समयानुसारं सद्यवर्गाः अपि प्रारब्धाः। 10वी कक्षायाः कृते संस्थायाः सर्वे पदाधिकारिणः सर्वेषु उपक्रमेषु सोत्साहं सहभागिनः भवन्ति। विशेषतः संस्थायाः अध्यक्षः आदरणीयः डॉक्टर विकास हजर्नीस महोदयः सर्वदा विविधान् प्रकल्पान् कर्तुं प्रेरयति। महाभागस्य प्रेरणया एव एतस्याः व्याख्यानमालायाः आयोजनं शक्यम् अभवत्। अस्याः व्याख्यानमालायाः आयोजने संस्कृतभारत्याः कार्यकर्तारः साहाय्यं कृतवन्तः। तेभ्यः अहं भूरि धन्यवादान् ददामि। एवं च यैः प्रत्यक्ष अप्रत्यक्षरूपेण सहकार्यं कृतं तेभ्यः सर्वेभ्यः धन्यवादः। अतिथिमहोदयेन बहु मूल्यं मार्गदर्शनं कृतं। कथं मनसः नियन्त्रणं, कथं सम्यक् आहारस्य महत्त्वं, यत् किमपि मार्गदर्शनम् अतिथिमहोदयेन कृतं तदपि बहु उत्तमं। तद् अस्माकं सर्वेषां लाभाय एव। तर्हि
एतादृशः कार्यक्रमः पुनः पुनः भवेत्, एतादृशः प्रयत्नः सुरवाणी सर्वदा करिष्यति एव। एतदुक्त्वा अहं विरमामि। क्षम्यतां पुनरेकवारं, प्रारम्भे किमपि कारणं समस्या उद्भूता, अतः अधुना परिचयं कारयामि। धन्यवादः। श्वस्तन व्याख्यानविषये वदति वा महोदय? हा, श्वस्तनव्याख्यानम् अस्ति श्री महाबलभट्ट महाबलभट्ट महोदयस्य गोवास्थिते ते विद्वानः, तेषां व्याख्यानं श्वः षड्वादने एव भविष्यति। शान्तिमन्त्रं वदामः वा अन्ते? अहं वदामि, सर्वे शृण्वन्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। अस्तु, पुनर्मिलामः।